किं कर्म किमकर्मेति कवयोऽप्यत्र मोहिता तत्ते कर्म प्रवक्ष्यामि यद् मोक्षसे अशुभात् किं कर्म किम् अकर्म इति कवयः

कवयोऽप्यत्र मोहिताः कवयोऽप्यत्र मोहिताः तत्ते कर्म प्रवक्ष्यामि तत्ते कर्म प्रवक्ष्यामि यज्ञात्वा मोक्षते शुभात् किं कर्म किमकर्मेति कवयोप्यत्र मोहिताः किं कर्म किमकर्मेति कवयोऽप्यत्र मोहिताः तत्ते कर्म प्रवक्ष्यामि यज्ञात्वा मोक्षते शुभात् तत्ते कर्म प्रवक्ष्यामि यज्ञात्वा मोक्षसे शुभा किङ्कर्म किमकर्मेति कवयोऽप्यत्र मोहिताः तत्ते कर्म प्रवक्ष्यामि यज्ञात्वा मोक्षते शुभात् किङ्कर्म